कल्याण मंदिर स्तोत्रम्। कल्याणमन्दिरमुदारमवद्यभेदी भीताभयप्रदमनिन्दितमङ्घ्रिपद्मं संसारसागरनिमज्जदशेषजन्तु पोतायमानमभिनम्य जिनेश्वरस्य। यस्य स्वयं सुरगुरुर्गरिमाम्बुरासे स्तोत्रं सुविस्तृतमतीर्न विभुर्विधातुं तीर्थेश्वरस्य कमठस्मयधूमकेतोस्तस्याहमेष किल संस्तवनं करिष्ये। सामान्यतोऽपि तव वर्णयितुं स्वरूपमस्मादृशा कथमधीश भवन्त्यधीशा। द्रष्टोऽपि कौशिकशिशुर्यदि वा दिवान्धो रूपं प्ररूपयति किं किल घर्मरश्मे। मोहक्षयादनुभवन्नपि नाथमर्त्यो नूत्नं गुणान् गणयितुं न तव क्षमेत। कल्पान्तवान्तपयसा प्रकटोऽपि यस्मान् मीयेत केन जलधिर्ननु रत्नराशि। अभ्युद्यतोऽस्मि तव नाथ जडाशयोऽपि कर्तुं स्तवं लसदसङ्ख्यगुणाकरस्य। बालोऽपि किं न निजबाहुयुगं वितत्य विस्तीर्णतां कथयति स्वधियाम्बुरासे। ये योगिनामपि न यान्ति गुणास्तवेश वक्तुं कथं भवति तेषु ममावकाश। जाता तदेवमसमीक्षितकारितेयं जल्पन्ति वा निजगिराननुपक्षिणोऽपि। आस्तामचिन्त्य महिमाजिनसंस्तवस्ते नामापि पाति भवतो भवतो जगन्ति। तीव्रातपोपहतपान्तजनान्निदागे प्रीणाति पद्मसरसः सरसोऽनिलोऽपि। हृद्वर्तिनि त्वयि विभो शिथिलीभवन्ति जन्तोक्षणेन निविडापि कर्मबन्धा। सद्यो भुजङ्गममया इव मध्यभागमभ्यागते वनशिखण्डिनि चन्दनस्य। मुच्यन्ते एव मनुजा सहसा जिनेन्द्र रौद्रैरुपद्रवसतस्त्वयि वीक्षितेऽपि। गोस्वामिनि स्फुरिततेजसि द्रष्टमात्रे चोरैरिवासुपसवः प्रपलायमाने। त्वं तारको जिन कथं भविनां त एव त्वामुद्वहन्ति हृदयेन यदुत्तरन्त। यद्वा धृतिस्तरति यज्जलमेष नूनमन्तर्गतस्य मरुतः सखिलानुभाव। यस्मिन्नरप्रभतयोऽपि हतप्रभावा सोऽपि त्वया रतिपतिक्षपितक्षणेन। विद्यापिताहुतभुजः पयसा तेन पीतं न किं तदपि दुर्धरवाडवेन। स्वामिन्नल्पगरिमाणमपि प्रपन्नास्त्वां जन्तवः कथमहो हृदये ददाना। जन्मोदधिं लघुतरन्त्यतिलाघवेन चिन्तो न हन्त महतां यदि वा प्रभाव। क्रोधस्त्वया यदि विभो प्रथमं निरस्तो ध्वस्तास्तदा वद कथं किल कर्म चौरा। प्लोसत्यमुत्र यदि वा शिशिरापि लोके नीलद्रुमाणि विपिनानि न कम्यमानि। त्वां योगिन जिन सदा परमात्मरूप मन्वेषयन्ति हृदयाम्बुज कोशदेशे। भूतस्य निर्मलरुचेर्यदि वा किमन्य दक्षस्य सम्भवपदं ननु कर्णिकाया। ध्यानच्छिने स भवतो भविनः क्षणेन देहं विहाय परमात्मदशा व्रजन्ति। तीव्रानलादुपलभावमपास्य लोके चामीकरत्वमचिरादिव धातुभेदा। अन्तः सदैव जिनयस्य विभाव्यसे त्वं भव्ये कथं तदपि नाशयसे शरीरम्। एतत्स्वरूपमथमद्य विवर्तिनो हि। यद्विग्रहं प्रशमयन्ति महानुभावा। आत्मा मनीषिभिरयं त्वद्भेदबुद्ध्या ध्यातो जिनेन्द्र भवतीह भवत्प्रभाव। पानीयमप्यमृतमित्यनुचिन्त्यमानं किं नाम नो विषविकारमपाकरोति। त्वामेव वीततमसं परवादिनोऽपि नूनं विभो हरिहरादिधिया प्रपन्ना। किं काचकामलिभिरीशसितोऽपि शङ्खो नो गृह्यते विविधवर्णविपर्ययेण। धर्मोपदेशसमये सविधानुभावा दास्तां जनो भवति ते तरुरप्यशोक। अभ्युद्गते दिनपतौ समहीरुहोऽपि किं वा विबोधमुपयाति न जीवलोक। चित्रं विभो कथमवाङ्मृतव्रन्तमेव विष्वक्पतत्यमिरलासुरपुष्पवृष्टि। त्वद्गोचरेषु मनसां यदि वा मुनीश गच्छन्त नूनमद एव हि बन्धनानि। स्थाने गभीरहृदयोदधि सम्भवायां पीयूषतां तव गिरः समुदीरयन्ति। पीत्वा यतः परमसम्मदसङ्गभाजो भव्या व्रजन्ति तरसाप्यजरामरत्वम्। स्वामिन् सुदूरमवनम्य समुत्पतन्तो मन्ये वदन्ति शुचयः सुरचामरौघा। यस्मै नतिं विदधते मुनिपुङ्गवाय ते नूनमूर्ध्वगतया खलु शुद्धभावा। श्यामं गभीरगिरमुज्ज्वल हेमरत्न सिंहासनस्थमिह भव्यशिखण्डिनस्त्वाम्। आलोकयन्ति रभसेन नदन्तमुच्चैः चामीकराद्रिशिरसीव नवाम्बुवाहम्। उद्गच्छतां तव सितिद्युतिमण्डलेन लुप्तच्छदच्छविरशोकतरुर्बभूव। सान्निध्यतोऽपि यदि वा तव वीतराग निरागतां व्रजति को न सचेतनोऽपि। भो भो प्रमादमवधूय भजध्वमेन मागत्य निवृत्तिपुरीं प्रतिसार्थवाहम्। एतन्निवेदयति देव जगत्त्रयाय मन्ये नदन्नभिनव सुरदुन्दुभिस्ते। उद्योतितेषु भवता भुवनेषु नाथ तारान्वितो विदुरयं विहताधिकार। मुक्ताकलापकलितोल्लसितातपत्र व्याजात्रिदाग्रततनुर्ध्रुवमभ्युपेत। स्वेन प्रपूरितजगत्त्रयपिण्डितेन कान्तिप्रतापयशसामिव सञ्चयेन। माणिक्यहेमरजत प्रविनिर्मितेन सालत्रयेण भगवन् नभितो विभासि। दिव्यस्रजोजिननमत्रिदशाधिपाना मुत्सृज्य रत्नरचितानपि मौलिबन्धान्। पादौ श्रयन्ति भवतो यदि वा परत्र त्वत्सङ्गमेषु मनसो न रमन्त एव। त्वन्नाथ जन्मजलधिर्विपराङ्मुखोऽपि यत्तारयस्य सुमतो निजपृष्ठलग्नान्। युक्तं हि पार्थिवनृपस्य सतस्तवैव चित्रं विभो यदसि कर्म विपाकशून्य। विश्वेश्वरोऽपि जनपालकदुर्गतस्त्वं किं वाक्षरं प्रकृतिरप्यलिपिस्त्वमीश। अज्ञानवत्यपि सदैव कथञ्चिदेव ज्ञानं त्वयि स्फुरति विश्वविकासहेतु। प्राग्भारसम्भृतनभांसि रजांसि रोषा तुत्थापितानि कमठेन शठेन यानि। छायापि तैस्तव ननाथ हता हतासो ग्रस्तस्त्वमीभिरयमेव परं दुरात्मा। यद्गर्जदूर्जितघनौघमदभ्रभीम भ्रश्यत्तडिन्मुसलमांसलघोरधारं। दैत्येन मुक्तमत दुस्तरवारिदध्रे। तेनैव तस्य जिनदुस्तरवारिकृत्यं ध्वस्तोर्ध्वकेशविकृताकृतिमर्त्यमुण्ड प्रालम्बभृद्भयदवक्त्रविनीर्यदग्नि प्रेतव्रज प्रतिभवन्तमपीरितोय सोऽस्याभवत्प्रतिभवं भवदुःखहेतु। धन्यास्त एव भुवनाधिपये त्रिसन्ध्य माराधयन्ति विधिवद्विधुतान्यकृत्या भक्त्योलसत्पुलकपक्ष्मलदेहदेशा पादद्वयं तव विभो भुवि जन्मभाज। अस्मिन्नपारभववारिनिधौ मुनीश मन्येन मे श्रवणे गोचरतां गतोऽसि। आकर्णिते तु तव गोत्रपवित्रमत्रे किं वा विपद्विसदरिं सविधं समेति। जन्मान्तरेऽपि तव पादयुगं न देव मन्ये मया महतमिहितदानदक्षं। तेनेह जन्मनि मुनीश पराभवानां जातो निकेतनमहं मथिताशयानां। नूनं न मोहतिमिरावृतलोचनेन पूर्वं विभो सकृदपि प्रविलोकितोऽसि। मर्माविदो विदुरयन्ति मामनर्था प्रोद्यत्प्रबन्धकतया कथमन्यथैतै। आकर्णितोऽपि महितोऽपि निरीक्षितोऽपि नूनं न चेतसि मया विधृतोऽसि भक्त्या। जातोऽस्मि तेन जनबान्धवदुःखपात्रं यस्मात् क्रिया प्रतिफलन्ति न भावशून्या। त्वं नाथ दुःखिजनवत्सल हे शरण्य कारुण्यपुण्यवसते वसिनां वरेण्य। भक्त्या न ते मयि मयेश दयां विधाय दुःखाङ्कुरोद्दलनतत्परतां विधेहि। निःसङ्ख्यसारशरणं शरणं शरण्यं मासाद्य साधितरिपो प्रथितावदानं। त्वत्पादपङ्कजमपि प्रणिधानवन्द्यो वन्द्योऽस्मि चेद्भुवनपावन हाहतोऽस्मि। देवेन्द्रवन्द्यविदिताखिल वस्तुसार संसारतारकविभो भुवनाधिनाथ। त्रायस्वदेव करुणाहृदं मां पुनीः सीदन्तमद्य भयद व्यसनाम्बुरासे। यद्यस्ति नाथ भवद्रङ्घ्रिसरोरुहाणां भक्ते फलं किमपि सन्तत सञ्चिताया। तन्मे त्वदेकशरणस्य शरण्यभूया स्वामी त्वमेव भुवनेत्र भवान्तरेऽपि। इत्थं समाहितधियो विधिवज्जिनेन्द्र सान्द्रोलसत्पुलककञ्चुकिताङ्गभागा। त्वद्बिम्बनिर्मलमुखाम्बुज बध्यलक्ष्यां ये संस्तवं तव विभो रचयन्ति भव्या। जननयनकुमुदचन्द्र प्रभास्वरा स्वर्गसम्पदो भुक्त्वा ते विगलितमलनिचया अचिरान्मोक्षं प्रपद्यन्ते। इति कुमुदचन्द्र आचार्य रचित कल्याण मंदिर स्तोत्रं समाप्तम्।